शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओ सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। वयमिदानीं पञ्चदशाध्यायं पठामः। पञ्चदशाध्याये गीतायाः पञ्चदशाध्यायं पठामः। तत्र सप्तमश्लोकः अस्माभिः पठितः। सप्तमश्लोकः एवमासीत्। ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति इत्युक्तमासीत्। जीवलोके अत्र एकं मुख्यः विषयः श्रीकृष्णेन उक्तः। ममैवांशो जीवलोके जीवभूतः सनातनः। वयं सर्वेपि भगवतः अंशाः एव इति, परमात्मनः अंशाः एव इति। जीवो ब्रह्मैव नापरः इति खलु वेदान्तस्य सिद्धान्तः। एवम् अंशः इत्युक्ते अंशांशि भावः इति संस्कृतभाषायां वर्तते। अंश अंशी इति अवयव अवयवी इति वत्। अंशः इत्युक्ते किमपि पार्ट् इति। यदि परमात्मनि अंशाः सन्ति वा, वस्तुतः अंशाः सन्ति वा इत्युक्ते वस्तुतः अंशाः न सन्ति। अंशाः इव इति स्वीकरणीयम्। अंशाः इव इति स्वीकरणीयं, न तु वस्तुतः तत्र इन्फिनिटी वर्तते। इन्फिनिटी किञ्चिदिव किञ्चित् छेदनं कृत्वा लघु लघु अंशाः अथवा लघु लघु खण्डाः कृताः इति न स्वीकरणीयम्, इति न मन्तव्यम् अस्माभिः। अंशाः इत्युक्ते अंश इव इति। सर्वत्र व्याप्तं चैतन्यम् अस्मासु अपि वर्तते। या देवी सर्वभूतेषु चेतनेत्यभिधीयते इति उक्तं खलु। चेतना इति अभिधीयते इति। सर्वभूतेषु चेतना इत्यभिधीयते। या चेतना पिपीलिकायां वर्तते सा एव चेतना अस्मासु अपि वर्तते। सर्वत्र सा एव चेतना सर्वेषु भूतेषु अपि वर्तते। एवम् अंश इव इति अर्थात् ममैवांशो जीवलोके जीवभूतः सनातनः अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति वयं शृणुमः खलु। अन्तःकरणावच्छिन्नं चैतन्यं यथा घटावच्छिन्नः आकाशः वर्तते, प्रतिबिम्ब सूर्यः वर्तते। एवं यथा प्रतिबिम्बसूर्यः सूर्यस्य अंशः इव वर्तते, एवमेव घटाकाशः अपि आकाशस्य अंश इव वर्तते। एवमपि अत्रापि भगवतः अंशाः एव वयं शुद्ध अन्तःकरणावच्छिन्नं चैतन्यं यद्वर्तते। एवम् अत्र तत् चैतन्यं तदेव चैतन्यं जीवभूतः इत्युक्ते जीव इव व्यवहरति। चैतन्यं वस्तुतः जीवः न जातः। जीवः इत्युक्ते शरीरेन्द्रियसङ्घातेन सह तादात्म्यमापन्न अहमेव इदं शरीरम् अहमेव इति तादात्म्यमापन्न यदा तादात्म्यमाप्नोति तदा एव जीवः इति कथ्यते। एवं जीवभूतः इत्युक्ते वस्तुतः शरीरेन्द्रियसङ्घातः नास्ति, तथापि शरीरेन्द्रियसङ्घातेन सह तादात्म्यं प्राप्य तद् सः जीवः इव व्यवहरति इति अत्र मुख्यः विषयः। तदानीं किं शरीरेन्द्रियसङ्घातः कुतः कुतः आगच्छति? प्रकृतेः एव। प्रकृतिस्थानि मनःषष्ठादीन्द्रियाणि। मनः प्रकृतेः विकारः एव। इन्द्रियाणि सर्वाण्यपि प्रकृतेः विकाराः एव। एवं प्रकृतेः विकाराः एव तत्रैव प्रकृतेः लीनाः सन्ति, तानि एव स्वीकृत्य पुनः जन्म प्राप्नोति। वयं द्वितीयाध्याये अपि एकं श्लोकं पठितवन्तः। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरः अपराणि नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि इति वयं पठितवन्तः। तत्र यथा जीर्णानि वासांसि परित्यज्य नवानि मनुष्यः गृह्णाति, एवमेव शरीराणि विहाय जीर्णानि अन्यानि संयाति, अन्यानि गच्छति, अन्यानि स्वीकरोति। देही इति उक्तम्। देही इति शब्दस्य अर्थः कः? देहः अस्यास्ति इति देही। यथा गृहम् अस्यास्ति इति गृही। अहं गृही इति वदामि चेत् अहं गृहं नास्मि, गृहम् अस्ति, मम गृहम् इति वदामि, अहं गृही। एवमेव धनी धनी इति वदामः चेत् धनं यस्य अस्ति सः धनी, धनमेव सः न भवति।
एवमेव देही इत्युक्ते देहमेव स न भवति, देहः एव स न भवति। देहः अस्ति, देहः अन्यः जीवः वस्तुतः जीवः वस्तुस्वरूपतः स्वरूपतः जीवः अन्यः इति, स्वरूपतः चैतन्यरूपं खलु। एवम् इदानीं वासांसि जीर्णानि यथा विहाय नवानि वस्त्राणि कुतः आगच्छन्ति इत्युक्ते मार्केट् तः आगच्छन्ति अस्माकं सर्वेषां, परन्तु शरीराणि कुतः आगच्छन्ति इत्युक्ते प्रकृतेः एव आगच्छन्ति। कथं कथम् आगच्छन्ति इति अग्रिमश्लोकेषु तत्र वर्णितमस्ति। अष्टम नवम दशम श्लोकेषु तत्र वर्णितमस्ति। श्रीनिवासः कृपया पठतु अष्टमश्लोकम्। तथैव आचार्य। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। शरीरं यद् अवाप्नोति, यद् इत्युक्ते यत् यत् अवाप्नोति, यत् च अपि, यत् च अपि, यच्चापि, यत् च अपि उत्क्रामति ईश्वरः गृहीत्वा एतानि संयाति वायुः गन्धान् इव आशयात्। यदा वायुः वाति, वाति इत्युक्ते इट् ब्लोस्, विण्ड् ब्लोस् इति। यदा वायुः वाति इति शब्दः अत्र, यदा वायुः वाति तदा पुष्पाणाम् उपरि यदा वाति तदा किं करोति, पुष्पाणां गन्धमपि स्वीकृत्य गच्छति। पुष्पाणां गन्धः कुत्र वर्तते इत्युक्ते पुष्पाणां बड् इति वदामः। पुष्पम् एवमस्ति चेत् पुष्पाणां बड् इति वर्तते। आशयः इति, आशयः इत्युक्ते आशेरते सर्वाणि अस्मिन् इति आशयः इति वयं तत्र अन्यत्र पठितवन्तः खलु। आशेरते तत्र सर्वः गन्धः तत्रैव शेते इति एवम् आशयः, आशय इत्युक्ते तत् बड्, ततः एव तत्रैव गन्धः वर्तते खलु, न तु तत्र पेटल् मध्ये तत्र न वर्तते। परन्तु यदि वयं समीपं स्वीकृत्य यदि तत्र आघ्राणं कुर्मः चेत् तदा आशयादेव गन्धः आगच्छति। वायुः किं करोति, वायुः एव आशयात् गन्धं स्वीकृत्य तत् सर्वत्र प्रसारयति, सर्वताभितः प्रसारयति। एवं यथा वायुः गन्धान् स्वीकृत्य गच्छति, एवमेव अयं जीवः शरीरं, नूतनं शरीरं यदा आप्नोति, नूतनं शरीरं यदा प्राप्नोति तदानीमेव खलु नूतनं पुरातनं शरीरं गतम्, इदानीं नूतनं शरीरं प्राप्तव्यम्। अत्र कः मास्टर् कः, तत्र किमपि वर्तते, कः स्वीकर्ता कः इत्युक्ते लिङ्गशरीरः एव। लिङ्गशरीरः अपि तत्र जीवचैतन्यं वर्तते खलु। लिङ्गशरीरः इत्युक्ते मनः, इन्द्रियाणि, एवमेव प्राणः इत्यादीनि तत् सर्वं चैतन्यं अवच्छिन्नमेव तत्रापि। लिङ्गशरीरावच्छिन्नं चैतन्यम् इति वक्तुं शक्नुमः। तत् सर्वमपि यदा मनुष्य यत्र एकत्र मरणं प्राप्नोति तदानीं किं भवति, स्थूलशरीरं तत्रैव तिष्ठति, दह्यते, स्थूलशरीरं दह्यते एव। अनन्तरं किं भवति, सूक्ष्मशरीरं वर्तते। सूक्ष्मशरीरम् अन्यत् स्थूलशरीरं स्वीकरणीयं, कस्मात् कारणात् इत्युक्ते कर्मफलभोगाय कर्मफलभोगाय नूतनं शरीरं स्वीकरणीयमस्ति। सूकरदेहं वा गार्धपदेहं वा किमपि देहं स्वीकरणीयं भवति। तदानीं किं करोति, कर्मानुसारेण, स्वकर्मानुसारेण स्वीकरणीयं भवति। तत्र सूकरजन्म इति तत्र अस्ति चेत् सूकर सूकरस्य इन्द्रियाण्येव स्वीकरणीयानि। एवमेव गार्धवजन्म इत्युक्ते गार्धवस्य इन्द्रियाण्येव तत्र स्वीकरणीयानि। एवं शरीरं यत् इत्युक्ते यदा अवाप्नोति, पूर्वस्मात् शरीरात् यदा निर्गत्य नूतनं शरीरं यदा प्राप्नोति इति। नूतनं पुरातनात् शरीरात् निर्गतवान्, निर्गमनानन्तरं नूतनं शरीरम् इदानीं प्राप्तव्यमस्ति। एवं तस्मिन् समये यदा नूतनं शरीरम् अवाप्नोति, यदा च यत् च उत्क्रामति, उत्क्रामति इत्युक्ते प्रथमम् उत्क्रमणमेव,
एवं प्रथमम् उत्क्रमणं नूतन अनन्तरमेव नूतनशरीरस्य प्रापणमिति। यस्यापि उत्क्रामति, उत्क्रामति इत्युक्ते उत्क्रमति इति। उत्क्रमति इत्युक्ते निर्गच्छति, पूर्वस्मात् देहात् यदा निर्गच्छति इति। पूर्वस्मात् देहात् यदा निर्गच्छति नूतनं शरीरं यदा वाप्नोति इति। प्रथमम् एतत् अस्माभिः स्वीकर्तव्यं। यस्यापि उत्क्रामति ईश्वरः, ईश्वरः इत्युक्ते कः? न तु ईश्वरः तत्र मायावच्छिन्नं चैतन्यम् ईश्वरः इति न स्वीकरणीयम्। ईश्वरः इत्युक्ते देहे, शङ्कराचार्याः लिखन्ति देहादिसङ्घातस्वामी जीवः इति लिखन्ति ते। देहादिसङ्घातस्वामी, स्वामी इत्युक्ते तेषां सर्वेषां नियन्ता, नायकः, तेषां सर्वेषां नायकः, तेषां सर्वेषां नेता इति। बास् इति रूपेण शरीरेन्द्रियसङ्घातस्य बास् कः इत्युक्ते जीवः एव। एवं ईश्वरः देहादिसङ्घातस्य स्वामी इति। यदा उत्क्रामति, उत्क्रमणम् इत्युक्ते बहिः निर्गच्छति। उत्क्रमणं बहिः निर्गच्छति इति। क्रमधातोः अर्थः टु टेक् ए स्टेप् इति खलु, क्रमधातुः। एवं निर्गच्छति, बहिः निर्गच्छति, पूर्वस्मात् देहात् बहिः निर्गच्छति, अनन्तरं नूतनं देहं प्राप्नोति, इदानीं प्राप्तव्यमस्ति। तदा किं करोति? गृहीत्वा एतानि संयाति। एतानि गृहीत्वा एव संयाति। इन्द्रियाणि मनः गृहीत्वा, न केवलं तत्, सञ्चितं कर्म अपि। सञ्चितं कर्म, सञ्चितं कर्म इत्युक्ते इट् इस् लैक् ए बेगेज्। सञ्चितं, सञ्चि इति तेलुगु भाषायां वदामः वयं। सञ्चि इत्युक्ते बेग्, सञ्चितम् इत्युक्ते तत्र बेग् मध्ये स्थापितं सञ्चितं कर्म। तत् सर्वमपि स्वीकृत्य, एवमेव अस्माकं वासनाः इत्यादि, पूर्ववासनाः, संस्काराः इत्यादीनि सर्वाण्यपि स्वीकृत्य वयं गच्छामः। मनः इत्युक्ते मनसि एव संस्काराः सर्वे आगच्छन्ति। मनः स्वीकृत्य इति यदा वदामः, तत्रैव संस्काराः, संस्काराः, वासनाः इति शब्दयोः महान् भेदः नास्ति। वासना इति वासनाः इति वक्तुं शक्नुमः। संस्कारः, संस्कारः बहुविधाः संस्काराः भवन्ति। संस्काराः वासनारूपेण परिणमन्ति। एवं गृहीत्वा एतानि एतानि इत्युक्ते इन्द्रियाणि, मनः, प्राणश्च स्वीकृत्य संयाति, सम्यक् गच्छति। संयाति, सम् इति उपसर्ग, संयाति। वायुः गन्धान् इव आशयात्। गन्धः इति पुंलिङ्गशब्दः खलु, अतः गन्धान् इव आशयात्। वायुः आशयात् गन्धान् स्वीकृत्य यथा गच्छति तथैव लिङ्गशरीरम् अन्यत् देहं देहस्य अन्यस्य देहस्य प्राप्तिसमये इन्द्रियाणि, मनः सर्वाण्यपि स्वीकृत्य गच्छति। बैग् स्वीकृत्य गच्छति। यदा वयं कुत्रचित् टूर् मध्ये गच्छामः, तदानीं सर्वं बैगेज् इत्यादिकं स्वीकृत्य यथा गच्छामः, तथैव लिङ्गशरीरमपि एवमेव करोति इति। अनन्तरश्लोकं पठतु श्रीनिवास। श्रोत्रं चक्षुस्पर्शनं च। तथैव आचार्य। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। यस्मिन् श्लोके शरीरस्य स्वीकरणानन्तरं सः किं करोति इति, नूतनशरीरे, नूतनदेहे अथवा नूतन शरीरे कथं कार्यनिर्वहणं करोति, कथम् एतैः इन्द्रियैः कार्यनिर्वहणं करोति इति अस्मिन् समये, अस्मिन् श्लोके श्रोत्रं चक्षुः स्पर्शनं च रसनं प्राणम् एव च अधिष्ठाय मनः च अयम्। अधिष्ठाय मनः च अयम् च विषयान् उपसेवते। उपसेवते, उपसेवते इति एक एव शब्दः। उपसेवते इत्युक्ते स्वीकरोति, भुङ्क्ते इति। विषयान् उपसेवते, विषयाणाम् उपसेचनम् इत्युक्ते उपसेवनम् इत्युक्ते सेचनं न, उपसेवनम् इत्युक्ते विषयाणां भोगः इति। विषयाणां भोगः, भोगः इत्युक्ते तत्र पुण्यकर्म अपि भोगः एव भवति, पापकर्मणः फलमपि भोगः एव भवति। भोगः इत्युक्ते न केवलम् एन्जायमेण्ट् इति, सफरिङ्ग् अपि भोगः एव। भोगः इति संस्कृतभाषायां न्यूट्रल् शब्दः एव। कर्मफलभोगः इति यदा वदामः, न केवलं भोगः इति तेलुगुभाषायां वदामः चेत् भोगः इत्युक्ते एन्जायमेण्ट् इति पासिटिव् रूपेण वर्तते। परन्तु पुण्यकर्मणः फलमपि भोगः एव, पापकर्मणः फलमपि भोगः एव। एवं विषयान् उपसेवते, कर्मानुसारेण, स्वकर्मफलानुसारेण विषयान् भुङ्क्ते इति।
कदाचित् उत्तमं भोजनं प्राप्नोति, कदाचित् प्रथमं निकृष्टं भोजनं प्राप्नोति, कुत्रचित् किञ्चित् सम्मानं प्राप्नोति, कुत्रचित् अपमानं प्राप्नोति इत्यादीनि सर्वाण्यपि भोगशब्देन सूच्यन्ते अत्र। श्रोत्रं श्रोत्रं चक्षुः इति। श्रोत्रम् इत्युक्ते श्रवणेन्द्रियम् इति स्वीकरणीयं, न तु फिसिकल्, न तु गोलकम्, इन्द्रियगोलकं न, श्रवणेन्द्रियमिति स्वीकरणीयम्। श्रोत्रं श्रवणेन्द्रियं, चक्षुः इत्युक्ते नेत्रेन्द्रियम्, एवमेव स्पर्शनं च त्वगिन्द्रियम्, एवं सर्वाणि ज्ञानेन्द्रियाणि अत्र स्वीकरणीयानि। एकम् उक्तं चेत् अन्यान्यपि स्वीकरणीयानि इति तत्र उपलक्षणमिति वदामः। एकस्य प्रस्तावः कृतश्चेत् अन्ये अपि स्वीकरणीयाः इति तत्र उपलक्षणमिति वदामः। एवं श्रोत्रेन्द्रियं, नेत्रेन्द्रियं च त्वगिन्द्रियं च, रसनम् इत्युक्ते तत्र रसनेन्द्रियम्, एवं प्राणमेव च, प्राणः इति वर्तते खलु, तत्र प्राणमपि च, प्राणः इत्युक्ते शरीरे शक्तिः इति, शक्तिः प्राणमेव च, अनन्तरं च मनः च अधिष्ठाय इति स्वीकरणीयं। श्रोत्रं चक्षुः स्पर्शनं च रसनं प्राणमेव च मनः च अधिष्ठाय इति अनन्तरं स्वीकरणीयः। मनः च अधिष्ठाय इत्युक्ते स्वीकृत्य इति, अथवा वाशिंग ओवर दम, एतानि सर्वाणि अधिष्ठाय देहस्थः भूत्वा एतानि सर्वाणि अधिष्ठाय, अथवा शंकरानंद लिखति उपादाय इति, शंकरानन्दाः लिखन्ति उपादाय इत्युक्ते स्वीकृत्य, उपादाय इत्युक्ते उपादानम् इति स्वीकरणम्, उपादाय एतानि सर्वाण्यपि स्वीकृत्य इति। अधिष्ठाय इत्युक्ते लार्डिंग ओवर इत्यपि वक्तुं शक्नुमः। अधिष्ठाय तेषां सर्वेषामपि नेता भूत्वा स्थूलदेहं सर्वमपि अधिष्ठाय, स्थूलदेहं सूक्ष्मदेहमपि अधिष्ठाय, अनन्तरं किं करोति, विषयाः इत्युक्ते शब्द स्पर्श रूप रसगन्धाः, अस्माकं दृष्ट्या विषयाः के इत्युक्ते एते एव विषयाः, शब्दस्पर्श रूपरसगन्धाः, पञ्चविधाः विषयाः। उपसेवते इत्युक्ते भुङ्क्ते इति। अत्र शंकरानंद व्याख्यायाम् अत्र उत्तमः विषयः तत्र लिखितमस्ति स्पष्टतया। किमित्युक्ते एतेषां सर्वेषाम् इन्द्रियाणां च शरीरस्य च अधिनेता जीवः इति यदा वदामः, तदानीं जीवः अन्यः, एतत् सर्वमपि अन्यत्, एतत् सर्वमपि शरीरम् अन्यत्, जीवः अन्यः, शरीरेन्द्रियसङ्घातात् अयं जीवः विलक्षणः इति अत्र सूचितमस्ति इति ते लिखन्ति। इन्द्रियाणि प्रकृतिस्थानि खलु, प्रकृतिस्थानि तानि स्वीकरोति, इन्द्रियाणि प्रकृतिस्थानि। अहं बैग् स्वीकरोमि इति वदामि चेत् अहम् अन्यः, बैग् अन्यत्, एवमेव इन्द्रियाणि सर्वाणि स्वीकरोति, अन्यत् स्वीकरोति। एवमेव इन्द्रियाणि स्वीकरोति इत्युक्ते सूक्ष्मशरीरात् भिन्नः इति। एवमेव देहं त्यजति, देहं प्राप्नोति इति यदा वदामः, स्थूलदेहात् भिन्नः इति। सूक्ष्मदेहात् भिन्नः, सूक्ष्मदेहः स्थूलदेहादपि भिन्नः। एवञ्च अयं देहः कदाचित् भवति, कदाचित् न भवति। हेयः उपादेयः इति। हेयः इत्युक्ते इट् हेस् टु बि डिस्कार्डेड्। यथा जीर्णानि वस्त्राणि तत्र त्यक्तानि भवन्ति, एवमेव यथा नूतनानि वस्त्राणि स्वीकृतानि भवन्ति, एवमेव हेयः उपादेयः, उपादेयः इत्युक्ते स्वीकरणीयः इति। एवं हेयञ्च उपादेयञ्च इति। एवं शरीरं भोगायतनं, नूतनं शरीरं फलभोगायतनं भवति। भोगस्य आयतनम् इत्युक्ते स्थानं, कर्मफलभोगाय स्थानं भवति इति अत्र विषयः अस्मिन् श्लोके। अधिष्ठाय मनश्चायं विषयान् उपसेवते इति। अत्र किम् अनन्तरश्लोके अपि तत्र यदा एतानि सर्वाणि जायन्ते, एते सर्वे कार्यक्रमाः जायन्ते शरीरे, केचित् जनाः पश्यन्ति, ओ एवं भवति, अहं शरीरात् भिन्नः इति केचन जनाः पश्यन्ति। अहं शरीरात्, स्थूलशरीरात् भिन्नः, विलक्षणः, सूक्ष्मशरीरात् विलक्षणः, अहं मम स्वरूपं शुद्धब्रह्मस्वरूपमेव इति अत्यन्तं विरलाः जनाः। कुत्रचित् मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये इति उक्तरीत्या कश्चित् जानाति,
परन्तु बहवः जनाः न जानन्ति इति अग्रिमश्लोके श्रीकृष्णः वदति। दशमश्लोके श्रीनिवास पठतु। उत्क्रामन्तं स्थितं वापि। तथैवाचार्य। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। विमूढाः न पश्यन्ति एव। किं न पश्यन्ति? अहं देहेन्द्रियसङ्घातात् भिन्नः इति विमूढाः न पश्यन्ति। परन्तु ज्ञानचक्षुषः केचन जनाः एव पश्यन्ति। अयम् आत्मा अविक्रियः इत्येवम् अविक्रियः आत्मा अकर्ता आत्मा अभोक्ता आत्मा इति केचित् जनाः एव पश्यन्ति। गुणाः गुणेषु वर्तन्ते। शरीरेन्द्रियसङ्घाते यानि यानि कर्माणि क्रियमाणानि सन्ति तानि कर्माणि मया न क्रियमाणानि, परन्तु गुणा गुणेषु वर्तन्ते इति पञ्चमाध्याये अस्माभिः पठितः खलु। एवम् अत्यन्तं विरलाः केचन जनाः एव अत्यन्तं विरलाः भवन्ति तादृशाः मुमुक्षवः ज्ञानिनः च। परन्तु सर्वे जनाः विमूढाः न पश्यन्ति इति अत्र श्लोके। अत्र पदविभागं पश्यामः। उत्क्रामन्तम् उत्क्रमणम् इति पूर्वश्लोके अपि आगतः खलु। उत्क्रमणम् तत्र अष्टमश्लोके अष्टमश्लोके इदानीमेव पठितमस्माभिः। यच्चापि उत्क्रामति ईश्वरः। उत्क्रामति इत्युक्ते निर्गच्छति इति। उत्क्रामन्तम् इति किम्? उत्क्रामन् शब्दस्य द्वितीया एकवचनमेव। उत्क्रामन् किं तत्र शत्रुप्रत्ययः खलु। शत्रुप्रत्ययः उत्क्रामन् उत्क्रामन्तं परित्यजन्तं परित्यजन् उत्क्रमण उपरि उपरि निर्गच्छति उपरि निर्गच्छन् इतिवत्। उत्क्रामन्तं स्थितं वा स्थितं देहे एव स्थितं वा अपि भुञ्जानं वा गुणान्वितं भुञ्जानं भुञ्जानं वा गुणान्वितं गुणान्वितम् इति एक एव शब्दः। विमूढाः न अनुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः इति एकमेव पदं। ज्ञानचक्षुषः इति तत्र पश्यामः। किं विमूढाः पश्यन्ति। विमूढाः विविधं मूढाः इति। विविधं विभिन्नरूपेण मूढाः इति। वि प्लस् मूढाः इति खलु। विभिन्नरूपेण मूढाः न पश्यन्ति। विभिन्नरूपेण मूढाः इत्युक्ते शङ्कराचार्याः लिखन्ति विषयैः आकृष्टाः इति। शङ्कराचार्याणां भाष्यम् एकवारं पश्यामः। विमूढाः उत्क्रामन्तं पूर्वोपात्तं परित्यजन्तम् इति। उत्क्रामन्तं स्थितं वापि। स्थितम् इत्युक्ते देहे एव तिष्ठन्तं देहे एव वर्तते। भुञ्जानम् इत्युक्ते शब्दादींश्च उपलभमानं। भुञ्जानं भुञ्जानः इति शब्दः तत्रापि शानच् प्रयोग अस्ति खलु। भुञ्जानः भोक्तुं शीलमस्य इति भुञ्जानः इति। भुञ्ज भुञ्ज इति वा धातोः किं भुञ्जानः इति किं भवति? शानच् प्रत्ययः भवति खलु। भोक्तुं शीलमस्य इति अत्र अर्थः एवं भवति। विषयान् सेवन्तम् इति। भुञ्जानम् इत्युक्ते विषयान् सेवन्तं वा भोक्तुं शीलमस्य इति वा। जीवः वस्तुतः गुणान्वितः नास्ति। जीवः वस्तुतः गुणान्वितः नास्ति। गुणान्वितः इत्युक्ते गुणैः अन्वितः इति। अत्र किं परन्तु अत्र किं किं लिखितमस्ति? गुणान्वितमस्ति। भुञ्जानं वा गुणान्वितं। गुणैः बद्ध इव गुणैः अन्वितः इव। वस्तुतः गुणाः कुत्र? प्रकृतेः भागाः एव। प्रकृतेः भागाः एव सत्त्व रजस्तमो गुणाः इति। परन्तु जीवः बद्ध इव भाति। जीवः गुणान्वितः इव भाति। कथं शङ्कराचार्याः लिखन्ति? गुणान्वितं सुख दुःख मोहाद्यैः गुणैः अन्वितं। सुख दुःख मोहाद्यैः। सुख दुःख मोहाः अयं शब्दः पूर्वमपि अस्माभिः दृष्टः। सुखः इत्युक्ते सुखः न सुखं। सुखं कुत्र कथं? सत्त्वगुणात् सुखं भवति। सत्त्वात् सुखम् अर्थात् सत्त्वगुणवान् सर्वदा तत्र तुष्टिः भवति। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता इति तत्र तुष्टिः अपि सात्विकतुष्टिः इति। नमस्तस्यै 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 इति त्रिवारं कस्मात् कारणात् इत्युक्तं चेत् सात्विकतुष्टिः राजसतुष्टिः तामसतुष्टिः इति। एवमेव लज्जारूपेण एवमेव शक्तिः। शक्तिः इत्युक्ते सात्विकशक्तिः राजसी शक्तिः तामसी शक्तिः इति वत् तत्र सुखं नाम तत्र सत्त्वगुणात् निष्पन्नं सुखम्।
सर्वत्र सुखं यदा प्राप्नोति तत्र सत्त्वगुणस्य प्रकाशः वर्तते इति। यद्यपि लोभी अपि सुखं प्राप्नोति तत्रापि किञ्चिदिव सत्त्वगुणयुक्तमेव भवति इति। दुःखः दुःखः इत्युक्ते दुःखं दुःखं कदा कस्य कारणात् इत्युक्ते रजोगुणस्य कारणात् रजोगुणनिष्पन्नं दुःखमिति। एवमेव मोहाख्यैः मोह सुख दुःख मोहः मोहः कथं कस्मात् इत्युक्ते तमोगुण फलरूपेण तमोगुणस्य फलमेव मोहः इति। एवं सत्त्व रजस्तमोगुणैः इति इति अन्वितः इव गुणान्वितः अनुगतम्। अत्र गुणान्वितमिव इति अन्वितम् इत्युक्ते अनुगतमिति अन्वितं तैः associated with them or combined having them इति those traits इति वत् गुणान्वितं जीवः यद्यपि वस्तुतः गुणान्वितः नास्ति गुणान्वितः इव भाति इति। भुञ्जानं वा गुणान्वितम् एवं एवं सन्तं विमूढाः न अनुपश्यन्ति। विमूढाः कः अयं मनुष्यः इत्युक्ते जीवः एव। उत्क्रामन्तं वा उत्क्रामन् स्थितम् उत्क्रामन्तं स्थितं भुञ्जानं गुणान्वितं कः इत्युक्ते अत्र एकः शब्दः अध्याहाररूपेण स्वीकरणीयः एनं परमात्मानम् इति। उत्क्रामन्तम् एनं न पश्यन्ति स्थितम् एनं न पश्यन्ति भुञ्जानम् एनं न पश्यन्ति गुणान्वितम् एनं न पश्यन्ति। एनम् इति शब्दः अत्र अध्याहाररूपेण स्वीकरणीयः। एवं एनम् इत्युक्ते परमात्मानम्। अयं परमात्मा इत्युक्ते जीवः एव अयं जीवः एव वस्तुतः परमात्मा खलु। एवम् एनं परमात्मानं विमूढाः न अनुपश्यन्ति। विमूढाः आचार्याणां भाष्ये विमूढाः अत्र दृष्ट अदृष्ट विषय भोग बलाकृष्टचेतस्तया अनेकधा मूढाः इति शङ्कराचार्याः लिखन्ति। अनेकधा मूढाः विविधैः रूपैः मूढाः एते। कथं दृष्ट अदृष्ट विषय भोग आकृष्टचेतस्तया तेषां चेतः कथमस्ति इत्युक्ते दृष्टविषयैः आकृष्टम् एवमेव अदृष्टविषयैः आकृष्टम् एवम् एवं तेषां चेतः वर्तते। दृष्टविषयाः इत्युक्ते किं किं अस्मिन् लोके ये विषयाः प्राप्तव्याः उत्तमाः विषयाः अयम् उत्तमः एतत् प्राप्तव्यम् इति अस्माभिः चिन्त्यते खलु। तानि सर्वाण्यपि विषयाः दृष्टविषयाः। अदृष्टविषयाः इत्युक्ते शास्त्रेषु ये विषयाः उक्ताः एवं एतत् कर्म करोति चेत् भवान् स्वर्गलोकं गमिष्यति अथवा किमपि अन्यत् करोति चेत् अत्र वरुणलोकं गमिष्यसि अथवा किमपि अन्यत् करोति चेत् एवम् उत्तमं फलं प्राप्नोषि अथवा किमपि याम्यं पदं प्राप्नोषि अथवा वरुणपदं प्राप्नोषि इत्येवम् अस्माकं ग्रन्थेषु वर्तते खलु। तानि सर्वाण्यपि अदृष्टानि। दृष्ट अदृष्ट इत्युक्ते शास्त्रेषु उक्तानि परन्तु न केनापि दृष्टानि इति। अदृष्टानि दृष्ट अदृष्ट विषय आकृष्टचेतस्तया इति किमपि लिखन्ति ते। दृष्ट अदृष्ट विषय भोग बल भोग अहं तत् सुखम् अहं प्राप्स्यामि इत्येवं भोगबलाकृष्टया चेतस्तया अनेकधा मूढाः न अनुपश्यन्ति इति शङ्कराचार्याः लिखन्ति। अहो कष्टं वर्तते इति भगवान् इति अनुक्रोशति भगवान् इति शङ्कराचार्याः लिखन्ति। अस्मिन् श्लोके ध्वनिः कथं वर्तते काव्ये ध्वनिः इति वदामः। ध्वनिः इत्युक्ते द वे ही टेल्स् टोन् इति कथं वर्तते इत्युक्ते श्रीकृष्णः तान् सर्वान् दृष्ट्वा तत्र तत्र अनुकम्पां प्रकटयति। अनुकम्पा इत्युक्ते सिम्पति। अनुकम्पां प्रकटयति। अरे ते सर्वे मूर्खाः ते किमपि न जानन्ति एते सर्वे एवं कथं दृष्ट अदृष्टविषय भोगेषु भोगैः आकृष्टं तेषां मनः वर्तते। अनेकधा मूढाः इति अहो कष्टं वर्तते इति अनुक्रोशति भगवान् इति शङ्कराचार्याः लिखन्ति। तत्र श्रीकृष्णः अनुकम्पां प्रदर्शयति दयां प्रदर्शयति। एवं
विमूढाः न अनुपश्यन्ति। के पश्यन्ति इत्युक्ते पश्यन्ति ज्ञानचक्षुषः। ज्ञानः ज्ञानमेव चक्षुः येषां, ते ज्ञानचक्षुषः इति। यथा चारचक्षुः। चारचक्षुः इत्युक्ते चारचक्षुः कः? राजा। राजानः चारचक्षुषः भवन्ति खलु। चारैः पश्यन्ति। गावः पश्यन्ति गन्धेन। किमपि श्लोकः वर्तते, कश्चित् श्लोकः, चारैः पश्यन्ति राजानः इति कश्चित् श्लोकः वर्तते खलु। एवं राजानः चारैः पश्यन्ति, चारचक्षुषः इति, ज्ञानचक्षुषः इति। एवमेव पण्डिताः शास्त्रचक्षुषः भवन्ति इत्यपि। शास्त्रचक्षुषः इत्युक्ते शास्त्रम् एवं वदति इति। शास्त्रं सर्वेषु विषयेषु यदि शास्त्रोक्तं वर्तते वा न वा, शास्त्रविरुद्धं वर्तते वा इति शास्त्रदृष्ट्या एव पश्यन्ति ते शास्त्रचक्षुषः इति। इत्येवं ज्ञानचक्षुषः। अत्र ज्ञानं नाम किम्? आत्मज्ञानम्। आत्मज्ञानम् एव चक्षुः येषाम्। अर्थात् सर्वदा ज्ञाननिष्ठाः एव भवन्ति ते इति। ज्ञाननिष्ठाः भूत्वा यदा यदा शरीरे शरीरे इन्द्रियसङ्घातेन सह कर्माणि क्रियन्ते तदा अहं कर्ता न, अहं भोक्ता न, एवं न, अहं न भोक्ता, अहम् अकर्ता इति मनसि सर्वदा प्रतिष्ठा तत्र संस्थाप्य, तां भावनां मनसि संस्थाप्य एव ते व्यवहरन्ति। लोकव्यवहाराः तत्र अनिवार्याः भवन्ति खलु। कदा कदा अनिवार्याः लोकव्यवहाराः भवन्ति। कदाचित् यद्यपि वयं ज्ञानी गृहे एव तिष्ठति तदापि कश्चिदागच्छति। कश्चिदागत्य किमपि वादं प्रस्तावयति। कमपि वादं प्रस्तावयति। तदा तेन सह किञ्चित् भाषणं करणीयं भवति। तदा तस्मिन् समये एव किमपि अन्यत् तत्र घटना अन्यायसङ्घटना भवति। एवं भवति चेत् तदा किं करणीयम्? अहम् अकर्ता अभोक्ता इति सर्वदा मनसि मत्वा एव तेषु लोकव्यवहारेषु अपि व्यवहर्तव्यम्। अथवा व्यवहरति, सः एवं व्यवहरति। व्यवहर्तव्यमिति अस्माकं सर्वेषामपि आज्ञा। परन्तु ज्ञानी कथं वसति इत्युक्ते एवं व्यवहरति इति। विमूढा न अनुपश्यन्ति, पश्यन्ति ज्ञानचक्षुषः। शङ्कराचार्यः एवं लिखन्ति, प्रमाणजनितज्ञानचक्षुषः इति। प्रमाणजनितज्ञानम् अर्थात् शास्त्रप्रमाणजनितज्ञानम्। न केवलं शास्त्रमपि तु वैराग्यमपि। शास्त्रे वैराग्यं ज्ञानं द्वयोः अपि प्राधान्यं वर्तते खलु। न केवलं ज्ञानस्य अपि तु वैराग्यस्यापि। शमदमादि षट्कसम्पत्तिः तस्य अत्यन्तं प्राधान्यं वर्तते। तत् विना तूष्णीं ज्ञानं तत्र तूष्णीं ज्ञानेन शास्त्रपण्डितः एव भवति, न तु आत्मज्ञानी भवति। एवं विवेकसम्पन्नाः विविक्तदुष्टयः इत्यपि शङ्कराचार्याः लिखन्ति। अत्र किं ज्ञानचक्षुषः किं पश्यन्ति? अहम् असङ्गः, इन्द्रियाणि इन्द्रियार्थेषु चरन्ति, अहम् अकर्ता अभोक्ता इत्येव पश्यन्ति इति अत्र विषयः। अत्र विरमामः। कश्चित् प्रश्नः वर्तते वा श्रीनिवास? प्रश्नाः न सन्ति आचार्य। तर्हि अद्य विरमामः। हरिः ओम् तत्सत्।